सूक्तवाच इति सूक्तवाचः पृथिवीमातः मा कर्मा मा हिगुंसेर्मधु मधुमनिष्ये मनिष्ये मधु मधुजनिष्ये जनिष्ये मधु मधुवक्ष्यामि वक्ष्यामि मधु मधुवदिष्यामि वदिष्यामि मधुमतीम् मधुमतीम् देवेभ्यः मधुमतीमिति मधुमतीम् देवेभ्यो वाचमुद्यासम् उद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यः मनुष्येभ्यस्तम् तम्मा मा देवावन्तु अवन्तु शोभायै पितरः पितरो नो अनुमदन्तु मदन्विति मदन्तु वसवस्त्वा प्रबृहन्तु बृहन्तु गायत्रेण छन्दसाग्नेः प्रियं पाथ उपेहि इहि रुद्रास्त्वा प्रबृहन्तु बृहन्तु त्रैष्टुभेन छन्दसेन्द्रस्य प्रियं पाथ उपेहि आदित्यास्त्वा प्रबृहन्तु बृहन्तु जागतेन छन्दसा विश्वेषाम् देवानाम् प्रियं पाथ उपेहि इहि मान्दासु ते शुक्रमा धूनोमि भन्दनासु कोतनासु नूतनासु रेषीषु मेषीषु वाशीषु विश्वभृत्सु माध्वीषु विश्वभृत्स्विति विश्वभृतेषु माध्वीषु ककुहासु शक्वरीषु शुक्रासु ते शुक्रमा धूनोमि शुक्रन्ते ते शुक्रेण गृह्णाम्यह्नः अह्नो रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः अस्मिन्
तस्मिन्नुग्राः उग्रा अचुच्यमुः अचुच्यमुर्दिवः दिवो धाराः धारा असश्चत असश्चतेत्यसश्चत ककुहगुं रूपम् रूपम् वृषभस्य वृषभस्य रोचते रोचते बृहत् बृहत् सोमः सोमः सोमस्य सोमस्य पुरोगाः पुरोगाः शुक्रः पुरोगा इति पुरः गाः शुक्रः शुक्रस्य शुक्रस्य पुरोगाः पुरोगा इति पुरः गाः यत्ते ते सोमा सोमादाभ्यम् अदाभ्यम् नाम जागृवी जागृvi तस्मै तस्मै ते ते सोमा सोम सोमाय सोमाय स्वाहा स्वाहोषिक उषित्वम् त्वम् देवा देव सोमा सोम गायत्रेण गायत्रेण छन्दसा छन्दसाग्नेः अग्नेः प्रियम् प्रियम् पाथः पाथो अपि अपीः इह वशी वशी त्वम् त्वम् देवा देव सोमा सोमत्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसेन्द्रस्य इन्द्रस्य प्रियम् प्रियम् पाथः पाथो अपि अपीः इह्यस्मत्सखा अस्मत्सखा त्वम् अस्मत्सखेत्यस्मत् सखा त्वम् देवा देव सोमा सोम जागतेन जागतेन छन्दसा छन्दसा विश्वेशान् विश्वेशान् देवानाम् देवानाम् प्रियम् प्रियम् पाथः पाथो अपि अपीः इह्या आनः नः प्राणः प्राण एतु प्राण इति प्राणः एतु परावतः परावत परावत इति परावतः आन्तरिक्षात् अन्तरिक्षात् दिवः दिवस्परि परीति परि आयुः पृथिव्याः पृथिव्याधि अध्यमृतम् अमृतमसि असि प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वेति त्वा इन्द्राग्निमे इन्द्राग्नीन्द्र अग्नि मे वर्चः वर्चः कृणुताम् कृणुताम् वर्चः वर्चः सोमः सोमो बृहस्पतिः बृहस्पतिरिति बृहस्पतिः वर्चो मे मे विश्वे विश्वे देवाः देवा वर्चः वर्चो मे मे धत्तम् धत्तमश्विना अश्विनेत्यश्विना दधन्वेव वायत् यदीम् ईमनु अनुवोचत् वोचद्ब्रह्माणि
ब्रह्मणि वेरु उतत् तदिति तत् परिविश्वानि विश्वानि काव्यानेमिः नेमिश्चक्रम् चक्रमिव इवाभवत् अभवदित्यभवत् एतद्वै वा अपान्नामधेयम् नामधेयम् गुह्यम् नामधेयमिति नामधेयम् गुह्यम् यत् यदाधावाः आधावाबान्दासु आधावा इत्याधावाः मान्दासु ते शुक्रम् शुक्रमा धूनोमीति इत्याह आहापाम् अपामेव एव नामधेयेन गुह्येन नामधेयेनेति नामधेयेन गुह्येन दिवो वृष्टिमव रुन्धे शुक्रम् ते शुक्रेण गृह्णामीति इत्याह आहैतत् एतद्वै वा अन्धो रूपं यद्रात्रिः सूर्यस्य रश्मयो वृष्ट्या ईशतेऽह्नः अन्ध एव रूपेण सूर्यस्य रश्मिभिर्दिवः रश्मिभिरिति रश्मिभिः दिवो वृष्टिम् श्यावयत्या उग्रा अचुच्यवुरिति इत्याह आह यथा यजुरेव यथा यजुरिति यथा यजुः एतत् ककुहगुम् रूपम् वृषभस्य रोचते बृहदिति इत्याह आहैतत् एतद्वै वा अस्य ककुहगुम् रूपं यद्वृष्टिः रूपेणैव एव वृष्टिमव रुन्धे यत्ते ते सोमादाभ्यम् नाम जागृवीति इत्याह आहैषः एषः मयि हविः हविर्यजति यः योदाभ्यम् गृहीत्वा सोमाय जुहोति परा वै वा एतस्यायुः आयुः प्राण एति
प्राण इति प्राणः एति यः यो गुंशुम् अगुंशुम् गृह्णाति गृह्णात्या आनः नः प्राणः प्राण एतु प्राण इति प्राणः एतु परावतः परावत इति परावतः इत्याह आहायुः आयुरेव एव प्राणम् प्राणमात्मन् प्राणमिति प्राणम् आत्मन् धत्ते धत्ते अमृतम् अमृतमसि असि प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वेति इति हिरण्यम् हिरण्यमभि अभिव्यनिति अनित्यमृतम् अमृतम् वै वै हिरण्यम् हिरण्यमायुः आयुः प्राणः प्राणोऽमृतेन प्राण इति प्राणः अमृतेनैव एवायुः आयुरात्मन् आत्मन् धत्ते धत्ते शतमानम् शतमानम् भवति शतमानमिति शतमानम् भवति शतायुः शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रियः शतेन्द्रिय आयुषि शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठति तिष्ठत्यपः अप उपस्पृशति स्पृशति भेषजम् भेषजम् वै वा आपः आपो भेषजम् भेषजमेव एव कुरुते कुरुत इति कुरुते वायुरसि असि प्राणः प्राणो नाम प्राण इति प्राणः नाम सवितुः सवितुराधिपत्ये आधिपत्ये प्राणम् आधिपत्य इत्याधिपत्ये अपानम् मे अपानमित्यपानम् मेदाः दाश्चक्षुः चक्षुरसि असि श्रोत्रम् श्रोत्रम् नाम नाम धातुः धातुराधिपत्ये आधिपत्य आयुः आधिपत्य इत्याधिपत्ये आयुर्मे मेदाः दारूपम् रूपमसि असि वर्णः वर्णो नाम नाम बृहस्पतेः बृहस्पतेराधिपत्ये आधिपत्ये प्रजाम् आधिपत्य इत्याधिपत्ये प्रजाम् मे प्रजामिति प्रजाम् मेदाः दारुणम् ऋतमसि असि सत्यम् सत्यम् नाम नामेन्द्रस्य इन्द्रस्याधिपत्ये आधिपत्ये क्षत्रम् आधिपत्य इत्याधिपत्ये क्षत्रम् मे मेदाः दाभूतम् भूतमसि असि भव्यम् भव्यम् नाम नाम पितॄणाम् पितॄणामाधिपत्ये आधिपत्ये पाम् आधिपत्य इत्याधिपत्ये अपामोषधीनाम् ओषधीनाम् गर्भम्
गर्भन्धाः धाऋतस्य ऋतस्य त्वाव्योमने व्योमन ऋतस्य व्योमन इति वि ओमने ऋतस्य त्वाविभूमने विभूमन ऋतस्य विभूमन इति विभूमने ऋतस्य त्वाविधर्मणे विधर्मण ऋतस्य विधर्मण इति विधर्मणे ऋतस्य सत्याय सत्यायर्तस्य ऋतस्य ज्योतिषे ज्योतिषे प्रजापतिः प्रजापतिर्विराजम् प्रजापतिरिति प्रजापतिः विराजमपश्यत् विराजमिति विराजम् अपश्यत्तया तया भूतम् भूतम् च भव्यम् भव्यम् च सृजत असृजत ताम् ऋषिभ्यः ऋषिभ्यः स्थिरः ऋषिभ्य इत्यऋषिभ्यः तिरोदधात् अदधात्ताम् तान् जमदग्निः जमदग्निस्तपसा तपसा पश्यत् अपश्यत्तया तया वै सह पृश्नीन् कामान् असृजत असृजत तत्पृश्नीनाम् पृश्नित्वम् यत् पृश्नित्वमिति पृश्नित्वम् यत् पृश्नयः पृश्नयो गृह्यन्ते पृश्नीनेव तैः कामान् यजमानः यजमानो वा अपरुन्धे रुन्धे वायुः वायुरसि असि प्राणः प्राणो नाम प्राण इति प्राणः नामेति इत्याह आह प्राणापानौ प्राणापानवेव प्राणापानविति प्राण अपानौ एवाव अवरुन्धे रुन्धे चक्षुः चक्षुरसि असि श्रोत्रम् श्रोत्रम् नाम नामेति इत्याह आहायुः आयुरेव एवाव अवरुन्धे रुन्धे रूपम् रूपमसि असि वर्णः वर्णो नाम नामेति इत्याह आह प्रजामेव प्रजामिति प्रजाम् एवाव अवरुन्धे रुन्धऋतम् ऋतमसि असि सत्यम् सत्यम् नाम नामेति इत्याह आह क्षत्रम् क्षत्रमेव एवाव अवरुन्धे रुन्धे भूतम् भूतमसि असि भव्यम् भव्यम् नाम नामेति इत्याह आह पशवः पशवो वै वा अपामोषधीनाम् ओषधीनाम् गर्भः पशूनेव एवाव अवरुन्धे रुन्ध एतावद्वै पुरुषम् परितः परितस्तत् तदेव एवाव अवरुन्धे
रुन्धऋतस्य ऋतस्य त्वा व्योमने व्योमन इति वि ओमने इत्याह आहेयम् इयम् वै वा ऋतस्य व्योम व्योमेति वि ओम इमामेव अभिजयति जयत्यृतस्य त्वा विभूमने विभूमन इति विभूमने इत्याह आहान्तरिक्षम् वै वा ऋतस्य विभूमान्तरिक्षम् विभूमेति विभूम अन्तरिक्षमेव अभिजयति जयत्यृतस्य त्वा विधर्मणे विधर्मण इति विधर्मणे इत्याह द्यौर्वै वा ऋतस्य विधर्मदिवम् विधर्मेति विधर्म दिवमेव अभिजयति जयत्यृतस्य त्वा सत्यायेति इत्याह दिशो वै वा ऋतस्य सत्यम् दिश अभिजयति जयत्यृतस्य त्वा ज्योतिष इति इत्याह सुवर्गो वै सुवर्ग इति सुवहागः वै लोकऋतस्य ज्योतिः सुवर्गमेव सुवर्गमिति सुवहागम् एव अभिजयति एतावन्तो वै देवलोकास्तान् देवलोका इति देवलोकाः तानेव अभिजयति जयति सम्पद्यन्ते दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराजी विराडिति विराट् विराज्येव विराजीति विराजी अन्नाद्ये प्रति अन्नाद्य इत्यन्न अद्ये प्रतिष्ठति तिष्ठति देवा वै यद्यज्ञेन नावारुन्धत अवारुन्धत तत् अवारुन्धतेत्यवारुन्धत परैरव अवारुन्धत अरुन्धत तत् तत्पराणाम् परत्वम् यत् परत्वमिति परात्वम् यत्परे गृह्यन्ते यत् यदेव यज्ञेन अवरुन्धे तस्य
अवरुन्ध इत्यवरुन्धे तस्यावरुध्यै अवरुध्यैयम् अवरुध्या इत्यवरुध्यै यम् प्रथमम् गृह्णाति गृह्णातीमम् इममेव एव तेन लोकमभिजयति जयति यम् द्वितीयमन्तरिक्षम् अन्तरिक्षम् तेन यम् तृतीयममुमेव एव तेन लोकमभिजयति जयति यदेते गृह्यन्ते येषाम् लोकानामभिजित्या उत्तरेषु अभिजित्या इत्यभिजित्यै उत्तरेष्वहस्सु उत्तरेष्वित्युत्तरेषु अहस्वमुतः अहस्वित्यहसु अमुतोर्वाञ्चः अर्वाञ्चो गृह्यन्ते अभिजित्यैव अभिजित्येत्यभिजित्य इमान् लोकान् पुनरिमम् लोकम् प्रत्यवरोहन्ति यत् प्रत्यवरोहन्तीति प्रति अवरोहन्ति पूर्वेष्वहस्सु अहस्वित्यहसु इतः पराञ्चो गृह्यन्ते तस्मादितः इतः पराञ्च इमे यदुत्तरेषु उत्तरेष्वहस्सु उत्तरेष्वित्युत्तरेषु अहस्वमुतः अहस्वित्यहसु अमुतोर्वाञ्चः अर्वाञ्चो गृह्यन्ते तस्मादमुतः अमुतोर्वाञ्चः अर्वाञ्च इमे तस्मादयातयाम्नः अयातयाम्नो लोकान् अयातयाम्न इत्ययातयाम्नः लोकान् मनुष्या उपजीवन्ति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यादभ्यः अध्य ओषधयः अध्य इत्यद्भ्यः ओषधयः सम्भवन्ति भवन्त्योषधयः ओषधयो मनुष्याणामन्नम् प्रजापतिमिति प्रजा इति प्रजाः प्रजायन्ते जायन्त इति पराणनो अन्विति इति ब्रूयाद्यत् यद्गृह्णाति
गृह्णात्यभ्यः अभ्यस्त्वा अभ्य इत्यतेभ्यः औषधीभ्यः ओषधीभ्यो गृह्णामि ओषधीभ्य इत्योषधीभ्यः गृह्णामीति इति तस्मादभ्यः अभ्य ओषधयः अभ्य इत्यतेभ्यः ओषधयः सम्भवन्ति भवन्ति यत् गृह्णाति गृह्णात्योषधीभ्यः ओषधीभ्यस्त्वा ओषधीभ्य इत्योषधीभ्यः त्वा प्रजाभ्यः प्रजाभ्यो गृह्णामि प्रजाभ्य इति प्रजाभ्यः गृह्णामीति इति तस्मादोषधयः ओषधयो मनुष्याणामन्नम् अन्नं यद्गृह्णाति गृह्णाति प्रजाभ्यः प्रजाभ्यस्त्वा प्रजाभ्य इति प्रजाभ्यः त्वा प्रजापतये गृह्णामि प्रजापतय इति प्रजापतये गृह्णामीति इति तस्मात् प्रजापतिम् प्रजापतिमिति प्रजापतिम् प्रजा अनु प्रजा इति प्रजाः अनु प्रजायन्ते इति जायन्ते प्रजापतिर्देवासुरान् प्रजापतिरिति प्रजापतिः देवासुरान् सृजत देवासुरानिति देवा असुरान् असृजत तदनु अनुयज्ञः यज्ञोऽसृज्यत असृज्यत यज्ञम् छन्दागुंसि ते विश्वम् व्यक्रामन् अक्रामन् सः सोऽसुरान् असुराननु अनुयज्ञः अपाक्रामत् यज्ञम् छन्दागुंसि ते देवा अमन्यन्तामि अमी वै अमी इत्यमी वा इदमभूवन् यद्वयम् वयग्रस्मः स्म इति ते प्रजापतिमिति प्रजापतिम् उपाधावन् अधावन् सः अब्रवीत् प्रजापतिश्छन्दसाम् प्रजापतिरिति प्रजापतिः छन्दसाम् वीर्यमादाय तत् आदायेत्यादाय तदिवः लः दास्यामीति इति सः स छन्दसाम् वीर्यमादाय तत् आदायेत्यादाय एभ्यः प्रायच्छत् अयच्छत्तत् तदनु अनुछन्दागुंसि छन्दागस्य अपाक्रामन् छन्दागुंसि
छन्दागुंसि यज्ञः यज्ञस्ततः ततो देवाः देवा अभवन् परासुराः असुरायः य एवं छन्दसां वीर्यं वेदा श्रावयास्तु अस्तु श्रौषट्यज ये यजामहे वषट्कारो भवति वषट्कार इति वषट्कारः भवत्यात्मना अस्य भ्रातृव्यो भवति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कमध्वर्युः अध्वर्युरा श्रावयतीति इति छन्दसां वीर्यायेति इति एतद्वै छन्दसाम् श्रियः कान्ताय निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।